भगवते वासुदेवाय। ओं नमो भगवते वासुदेवाय। श्री श्री परमात्मने नमः। ओं श्रीमद् भगवत गीता अथ करन्यासः। ओं अस्य श्रीमद् भगवत गीता मलामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः। श्रीकृष्ण परमात्मा देवता अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकम्। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्ठाभ्यां नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति तर्जनीभ्यां नमः। अच्छद्वयो मदाह्योय मक्ले दोषस्य एव च इति मध्याभ्यां नमः। नित्य सर्वगतः स्थाणु रचोळयं सनातन इत्यानमिकाभ्यां नमः। पश्य मे पार्थरूपाणि शतशोतसहस्र इति कनिष्ठाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपृष्ठाभ्यां नमः। इति करन्यासः। अथ हृदयादिन्यासः। ओं नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा। अच्छद्वयो मदाह्योय मक्ले दोषस्य एव च इति शिखाय वौषट्। नित्य सर्वगतः स्थाणु रचोळयं सनातन इति कवचाय हुं। पश्य मे पार्थरूपाणि शतशोथसहस्र इति नेत्रत्रयाय वौषट्। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति अस्त्राय फट्। श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः। ओं पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतं वदेतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनी मम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं। नमस्तुते व्यास विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र जेन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवैत्रकपाणे ज्ञानमुद्राय कृष्णाय गीतामृते दुहे नमः। वसुदेवं सुतं देवं कंस चाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहने कर्णेन वेलाकुला। अशोस्तमा विकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवै रणनदी कैवर्तकः केशवः। पराशर्यवचः सरोजममलं गीतार्थ गन्धोत्कटं नानाख्यानकशरं हरिकथा सम्बोधनाबोधितं। लोके सज्जन षट्पदैरः पेप्यमानं मुदा भूया
भारत पंकजं कलिमल प्रध्वंसी नः श्रेयसे मुखं करोति वाचालं पंगुं लंघयते गिरिं यद्गुरुपादमहं वन्दे परमानन्दमाधवम्। ओं श्रीमद्भगवद्गीताथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेताजुजुश्चवः मामकाः पाण्डवाश्चैव किं कुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणामाचार्यमहितिं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरावकाश्रेषा भीमार्जुनसमायुधि जुजुधान विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् पुरुजिति कुन्तीभोजश्च शैवश्च नरपुङ्गवः द्युमामन्युश्च विक्रान्त उत्तमोश्चाद्य वीर्यवान् सौभद्र द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाजे तानि बुद्धद्विजोत्तम नायका मम सन्न्यस्य संज्ञार्थं तान् बब्रमीते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदतिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहारेण सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं तीदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्ष्यन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु बुद्धः पितामहः सिंहनादं विनोदोच्चै शङ्खं द्रध्वं प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणबाणकगोमुखः सहस्रैर्बाह्यहन्यन्त स शब्दस्तु मूलोऽभवत् ततः शेतेर्हैर्युक्ते महति स्यन्दने स्थितो माधव पाण्डवश्चैव दिव्यौ सख्युं प्रदध्नतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पुण्ड्रं दध्नु महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः श्रीखण्डी च महारथः धृष्टद्युम्न विराटश्च सात्यकिश्चापराजितः द्रुपद द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्नुः पृथक् पृथक् सघोषधातराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव त्वमूलव्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेता निरीखेऽहं योद्धुकामानवस्थितान् कैर्मय्या सह योद्धव्यन्मस्मिन् रणसमुद्यमे
जोष्यमानानवेक्ष्येऽहं च एतत्र समागतः धृतराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्त्वा हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम्। उवाच पार्थ पश्येतान् समवेतान् कुरुन्निति। तत्र पश्यत् स्थितान् पार्थ पितॄन्नथ पितामहान्। आचार्यान् तुलान् भ्रातॄन् पुत्रान् पौत्रान् सख्यंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कुन्तेयः सर्वान् बन्धुवस्थितान् कृपया परयाविष्टो विषीदर्निदमब्रवीत्। दुष्टे मंसजनं कृष्ण जुजुष्टुं समुपस्थितम्। अर्जुन उवाच सीदन्ति मम गात्राणि मुखं च परिशुष्यति। वेपथुश्च शरीरे मे रोमहर्षश्च जायते। गाण्डीवं संसते हस्त्वात् त्वक्चैव परिदह्यते। न च शक्नव्यमवस्थातुं भ्रमतीव च मे मनः। निमितानि च पश्यामि विपरीतानि केशव। न च श्रेयनुपश्यामि हत्वा स्वजनमाहवे। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च। किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च। तयिमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च। आचार्या पितरः पुत्रा तथैव च पितामहः। मातुलः श्वशुरा पुत्रः श्यालाः सम्बन्धिनस्तथा। एतान् हन्तुमिच्छामि हृतोऽपि मधुसूदनः। अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते। निहत्य धृतराष्ट्रान् का प्रीतिः स्यात् जनार्दन। पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः। तस्मान्नाह वयं हन्तुं धृतराष्ट्रान् स्वबान्धवान्। स्वजनं हि कथं हत्वा सुखिनः स्याम माधवः। यद्यपेते न पश्यन्ति लोभापहतचेतसः। कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं। कुलक्षयकृतं दोषं प्रपश्यभिर्जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः। धर्मे नष्टे कुलं कृष्ण अधर्म विभवत्युत। अधर्माविभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः। स्त्रीषु दुष्ट्वासु वाश्रेय जायते वर्णशङ्करः। शङ्करो नरका एव कुलघ्नानां कुलस्य च। पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रिया। दोषैरेतैः कुलघ्नानां वर्णशङ्करकारकैः। उच्चाद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वतः। उत्सर्णकुलधर्माणां मनुष्याणां जनार्दन। नरके नियतं वासो भवतीत्यनुशुश्रमः। अहो बत महत्पापं कर्तुं व्यवस्थिता वयं। यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः। यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः। धृतराष्ट्रारणे हन्युस्तन्मे क्षमेतरं भवेत्। संजय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थ उपाविशत्।
विसृज्य ससरं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद् भगवद्गीता सुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योग नाम प्रथम अध्याय। ओं श्री श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्ट मश्रुपूर्णाकुले क्षणं विषीदन्तमिदं वाक्य उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकल्मषमिदं विषमे समुपस्थितम् अनार्य जुष्टमसृज्य मकीर्तिकरमर्जुन। त्रैव्यं मास्मगम पार्थ नैत्यत्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्ततिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं शङ्के दृढं च मधुसूदनः। ईशुवे प्रतिजोत्स्नामि पूजाः वरिसूदन। गुरुन्न हत्वा हि महानुभावान् श्रेयभोक्तुं भक्ष्यमपि ह लोके। हत्वार्थकामांस्तु गुरुन्नुहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतत् विद्म कतरन्नगर्यो यद्वा जयेम यदिवा न जयेयु। जानेव हत्वा न जिजीविषाम स्तेव स्थिता प्रमुखे धृतराष्ट्रः। कार्पण्यदोषपहत स्वभाव पृच्छामि त्वां धर्म संमृढचेतः। यच्छ्रेय स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात् चक्षोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेश परन्तप। न जोष्य इति गोविन्द मुक्त्वा तृष्णिं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत। सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच ओङ्गशोच्यानन्वशोचस्त्वं प्रज्ञावादां सभाससे। गतासु न गतासुंश्च नानुशचन्ति पण्डिताः। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपः। न चैव न भविष्यामः सर्वे वह्यमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः। आगमापायिनो नित्या स्ताङ्खितिस्व भारत। जं हि न व्यथयन्ते ते पुरुषं पुरुषार्षभ। समदुःखसुखं धीरं संवृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टन्त स्तोनयस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि चेन सर्वमिदं ततं। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्या स्वक्त्वः शरीरिणः। अनाशिन प्रमेयस्य तस्मात् युद्धस्व भारत। जयेनं वेति हन्तारं जयसैन्यं मन्यते हतम्। उभौ त न विजानीत नायं हन्ति न हन्यते। ॐ न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः।
अजो नित्य शाश्वतयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं जयेन मजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं वांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संजाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं प्रदयन्त्यापो न शोषयति मारुतः अच्छद्वेयमदाह्योऽयमग्ले दोषस्य एव च नित्यः सर्वगतः स्थाणु रचोळोऽयं सनातनः अव्यक्तयमचिन्तयमविकार्ययमुच्यते तस्मादेवं विदित्वेन नानुशोचतु महर्षि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुव मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्यैव तत्र का परिवेदनः आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद् वदति तथैव चान्य आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्यनं वेद न चैव कश्चित् देहि नित्यमबोध्वेयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्मादियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते जदृच्छया च पपर्णं स्वर्गद्वारमपावृतं सुखी न क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयस्यन्ति ते व्ययां सम्भावितस्य चाकीर्ते मरणादितिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां समामहारथः येषां च त्वं बभूमतो भूत्वा जास्यसि लाघवम् अव्यावाच्यवादांश बहुं वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं तत दुःखतरं न किं हतो वा प्राप्स्यति स्वर्गं जित्वा वा भक्ष्यसे महीम् तस्मादुत्तिष्ठ कुन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ तत युद्धाय युज्यस्व नैवं प्रापमवाप्स्यसि एषा ते विहिता संख्ये बुद्धिर्योगेति मां शृणु बुद्ध्या युक्त जया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवाय न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि रेकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धय व्यवसायिनां जामि मां पुष्पितां वाचं प्रपद्यन्त्य विपश्चितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदान् क्रियाविशेष बहुलान् भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तया प्रभूतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते
त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्व नित्य सत्त्वस्तु निर्जोगक्षम आत्मवान् जावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूमा ते सङ्गस्तु कर्मणि योगस्तु कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वं जग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय वृद्धौ साराणमनिच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातिः उभे सुकृत दुष्कृते तस्मात् योगाय जुज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त्यनामयम् यदा ते मोहो कलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिभिः प्रतिपन्नाते यदा थास्यति निश्चला समाधावचला बुद्धि तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशवम् स्थितधि किं प्रभासेत किमासीति व्रजते किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्यवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेषु दुर्विघ्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते ज सर्वत्रानभिस्नेहः तदत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मङ्गानिव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निहाहारस्य देहिनां रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते चतुर्थेऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठितः ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गाश्चञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधा भवति सम्मोहः सम्मोहात् स्मृतिविभ्रम स्मृतिभंस्रात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेषु विषयान्द्रियश्चरन् आत्मैवस्य विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभवयत शान्ति प्रशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां जन्मो नुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्बसि तस्माज्जस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता जानीषा सर्वभूतानां तस्यां जागर्ति संयमी जस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्जमाणमचलं प्रतिष्ठं समुद्रमाप प्रविशन्ति जतवत् तद्वत् कामं
जं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। ॐ विहाय कामान् सर्वान् पुंमाश्चरति निःस्पृहः निर्ममो निरहङ्कार स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति। स्थित्वा सामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोग नाम द्वितीयोऽध्यायः। विराम। ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य येन श्रेयहमाप्नुयाम्। श्रीभगवान् उवाच लोकेऽस्मिन् विद्धा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा नैष्कर्म्यं पुरुषस्मृते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवसा कर्म सर्वप्रकृतिजे गुणैः। कर्मेन्द्रियाणि संयम्य जवास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्तेन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्यो ह्यकर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरन्। सः यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्वध्व मेषभस्तिष्ठकामधृक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरमवाप्स्यतः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः तैर्दत्तान् प्रदायेभ्यो च भुङ्क्तेस्तेन एव च यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात् अर्णा भवन्ति भूतानि पर्जन्यादर्णसम्भवः। यज्ञा भवति पर्जन्यो यज्ञकर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात्सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हज। अघायुरिन्द्रियो रामो मोघं पार्थ स जीवति। जस्त्वात्मरतिरेवेस्यादात्मतृप्तश्च मानवम् आत्मनैव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतनार्थो नाकृतनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्त सततं कार्यं कर्म समाचरन् असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धि मास्तिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तदेवेतरो जनः
स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानव्याप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्येयं न वर्तेयं जातु कर्मण्यतन्द्रितः। मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उश्चिदेयुर्मे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः। सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्ता श्चीकीर्षु लोकसङ्ग्रहं। न बुद्धिभेदं जनये तज्ञानां कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्तसमाचरन्। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः। अहङ्कार विमूढात्मा कर्तारहमिति मन्यते। तत्त्ववितुमहाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृते गुणसम्मूढा सजन्ते गुणकर्मसु तान् कृष्णबिन्दुमन्दान् कृष्णभिर्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशी निर्मम भूत्वा शुद्धस्व विगतज्वरः। जे मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तः न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। जे त्वेत्तभ्यसूयन्तो नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढास्तान् विधिनष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि। प्रकृतिं जानति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषे विवस्थितो तयोर्नवसमागच्छन्तो ह्यस्य परिपन्थिनो। श्रेयान् स्वधर्मो विगुणः परधर्म सुनिष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः। श्रीभगवान् उवाच काम एष क्रोध एष रजोगुणसमुद्भवः मोहासन महापाप्ना विन्ध्येनभिवैरिणम्। धूमेनाव्रियते वह्निः यथा दर्शो मलेन च जथोल्बेगनावृतो गर्भस्तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनोबुद्धि रस्याधिष्ठानमुच्यते। एतैर्विमोह्य प्रत्यस्य ज्ञानमावृत्य देहिनम्। तस्मात् त्वमिन्द्रियाणाद्यौ नियम्य भरतर्षभ। पाप्नानं प्रजह्यनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः च बुद्धे परतस्तु सः। एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मात्मना जहि शत्रुमहाबाहो कामरूपं दुरासदम्। एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मात्मना जहि शत्रुमहाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्याय विराम। ॐ श्री श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः
श्रीभगवान् उवाच इमं विवस्वते जोगं प्रोक्तवानहमव्ययम् विवस्वानमनवे प्राह मनुरीक्षा कवे ब्रवीत् एवं परम्परा प्राप्त मीमं राजर्षय विदुः सकालेन महता जोग नष्टः परन्तप स एवायं मया तेद्य जोगः प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुदूतमम्। ओं अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद् विजानीयान् त्वमादौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्यवेयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि जुगे जुगे जन्म कर्म च मे दिव्य मेवं च व्यतितत्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया ममुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागतः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवतः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयत्यत्र मोहितः तते कर्म प्रवक्ष्यामि च ज्ञात्वा मुख्यसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म च पश्येत् न कर्मणि च कर्मजः स बुद्धिमान् मनुष्येषु स युक्त कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जितः ज्ञानाग्निदकर्माणं तमाहु पण्डितं बुद्धः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तनिराश्रयः कर्मण्यभिप्रवृतोऽपि नैव किञ्चित् करोति यस्य निराशीर्य च चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावशुद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः जज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्यति श्रोत्रादानीन्द्रियाण्यन्य संयमाग्निषु जुह्यति सदादीन् विषयानन्य इन्द्रियाग्निषु जुह्यति
सर्वाणि इंद्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्यति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञाश्च जतयः संस्कृतव्रताः अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे निहताहाराः प्राणान् प्राणेषु जुह्यति सर्व्यप्येते यज्ञविदो यज्ञाख्यपितकल्मषः ओयं यज्ञशिष्टामृतो भुजो जानति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कृतन्य पुरुषोत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्म जान विद्धि तान् सर्वा नेवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञा जन यज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञानाय परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिन तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोह मेवं जास्यसि पाण्डव जेन भूतान्यशेषेण द्रक्ष्यस्यात्मनथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः प्रापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि तथैधांसि समिधोऽग्नि भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तश्च यं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति अज्ञश्चाश्रद्धध्यानश्च संशयात्मा विनश्यति नायं लोकेऽस्ति नो परो न सुखं न संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसंसरणय संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हुतस्तं ज्ञानसिनात्मनः छित्त्वेनं संशयं योग मातिष्ठोत्तिष्ठ भारतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोग नाम चतुर्थोऽध्यायः। विराट